गुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ एकोनपञ्चशततमं दशकम्। भवत्प्रभावा विदुरा हि गोपास्तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्ख्या प्रयातुमन्यत्र मनोवितेनुः। तत्रोपनन्दाभिदगोपवर्यो जगौ भवत्प्रेरणयौवनूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति। बृहद्वनन्तत् खलु नन्दमुख्या विदाय गोष्ठीनमभक्षणेन त्वदन्वितत्वज्जननी विनिष्ठा गरिष्ठयानानुगता विचेलुः। अनुमनोज्ञध्वनिदीनुपालीकुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्घ्यम्। निरीक्ष्य वृन्दावनमीशनन्दप्रसूनकुन्दप्रमुखद्रुमौघम् अमोदथाशाद्वलसान्द्रलक्ष्म्याः हरिन्मणिकुट्टिमपुष्टशोभम्। नवाकनिर्व्योढनिवासभेदेष्वशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रतः पर्यवलोकतास्त्वम्। अरालमार्गागतनिर्मलापाम् निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम्। मयूरकेकाशतलोभनीयं मयूखमालाशफलं मणीनाम् विरिञ्च गोवर्धनमैक्षतास्त्वम्। समन्ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां रागवतीमिवैकाम्। तथा विधेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् समामोथ कुमारकैस्त्वं समीरगेहाधिपपाहि रोगात्। इति श्रीमन्नारायणीये वृन्दावनप्रवेशं नाम एकोनपञ्चशततमं दशकं समाप्तम्। नारायणखिलगुरो भगवन्नमस्ते।